अथ पितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं
पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः
देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्
इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरा सदा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान्
नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनभ्युदधावपि नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभस्तथा द्यावापृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदादात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगीश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्ताभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यातमानस नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा